संस्कृत भारती उत्तरांचलस्य यूट्यूब वाहिन्यां सर्वेषां स्वागतम्। पूर्व वीडियो मध्ये वयं योगदर्शनस्य आरम्भं कृतवन्तः। इदानीं पर्यन्तं वयं दृष्टवन्तः चित्तवृत्तीनां निरोधः इति योगः अस्ति। चित्तस्य पञ्चवृत्तयः ताः क्लिष्टापि अक्लिष्टापि भवन्ति। प्रमाण, विपर्यय, विकल्प, निद्रा, स्मृति इति वृत्तयः सन्ति। वृत्तीनां निरोधः कथं करणीयः अस्ति इदानीम् एतत् विषये योगसूत्रकारः वदति। अभ्यास वैराग्याभ्यां तन्निरोधः इति सूत्रमस्ति अग्रिमम्। अभ्यासः च वैराग्यं च अभ्यास वैराग्ये एतयोः निरोधः एतेषां द्वारा चित्तवृत्तीनां निरोधः भवति। अभ्यासेन भवति, वैराग्येण च भवति। अभ्यासस्य विवरणम् अग्रे वदति। तत्र स्थितौ यत्नो अभ्यासः। चित्तस्य स्थिति निमित्तं यः यत्नः अस्ति तस्य नाम अभ्यासः। वयं पुनः पौन्येन चित्तस्य समस्थिति निमित्तं यत्किमपि प्रयत्नं कुर्मः तस्य नाम अभ्यासः। यतोहि अस्माकं चित्तं पुनः पुनः वृत्ति अनुरूपम् एव आचरति। तस्य स्वस्थिति निमित्तं यत्नः यः करणीयः भवति तस्य नाम अभ्यासः। अभ्यासेन चित्तस्य वृत्तयः शान्ताः भवन्ति। परन्तु कदा भवन्ति? अग्रिमे सूत्रे वदति। सतु दीर्घकाल नैरन्तर्य सत्कारा सेवितो दृढभूमिः। सः अभ्यासः तु दृढभूमि भवति। कदा भवति दृढभूमि? तस्य आधारः कदा दृढः भवति? तदा वदति दीर्घकालपर्यन्तं यदि तस्य आसेवनं कुर्मः। कदा दृढः भवति? निरन्तर्येण कुर्मः, अन्तरं विना कुर्मः, सत्कारपूर्वकं कुर्मः इति त्रयः अंशाः उक्ताः सन्ति अभ्यास विषये। अभ्यासः दीर्घकालपर्यन्तं करणीयः भवति, निरन्तर रूपेण करणीयः भवति, मध्ये खण्डित न भवेत् अभ्यासः, अथ च सत्कारपूर्वकं श्रद्धापूर्वकम् अभ्यासः करणीयः भवति। तदा सः अभ्यासः दृढभूमिः भवति इति अभ्यासः। अभ्यासेन अस्माकं चित्तवृत्तीनां निरोधः भवति। ततः अग्रे वशीकार संज्ञा इति वदति वैराग्यं भवति। सूत्रमस्ति। दृष्टानुश्रविक विषया वितृष्णस्य वशीकार संज्ञा वैराग्यम्। अस्माकं वृत्ति कुत्र गच्छति? दृष्ट विषयेषु गच्छति। वयं यत्किमपि पश्यामः, यत्किमपि वयम् अनुभवं कुर्मः, यत्किमपि वयम् आस्वादयामः, तादृश इन्द्रियगोचर विषयाः
पंचविधा विषया सन्ति। अत्र दृष्ट इति रूपेण तस्य इति शब्देन तस्य उल्लेखः कृतः अस्ति। तस्य अर्थः भवति पंचभिः इन्द्रियैः या अनुभूति प्राप्यते तादृशा दृष्टा विषया। अनुश्रविक विषयाः अनुश्रुति रूपेण अस्माकं पार्श्वे आगता दृष्टा तु न सन्ति, परन्तु विवरणं कुर्वन्ति। यदि एतादृशम् अनुष्ठानं कुर्वन्ति तर्हि एतादृशं फलं स्यात्, फलं भविष्यति, अथवा अमुक कार्यम् अनेन क्रमेण कुर्वन्ति तादृश विषयाः यत् कर्मकाण्डरूपेण यज्ञानुष्ठानं पूजाविधानम् इत्यादिकं श्रविकविषयाः सन्ति। तदा दृष्टविषया अनुश्रविकविषया। एतेषु वितृष्णा भवेत्। तृष्णा नाम तत्र आसक्ति भवति, इच्छा प्राप्तुं, तस्या नाम तृष्णा। दृष्टविषयेषु अनुश्रविकविषयेषु अस्माकं वितृष्णा यदा भवति श्रविकविषयेभ्यः यदा वितृष्णा भवति, चित्तस्य वशीकारः भवति, तस्य नाम अस्ति वैराग्यम्। एतादृशेन वैराग्येण अपि अस्माकं चित्तस्य वृत्तीनां निरोधः भवति। अभ्यास वैराग्याभ्यां तन्निरोधः एवं उक्तमस्ति। तेन अन्यत् ततः अग्रिमे पुरुषस्य ज्ञानेन अस्माकं आत्मा अस्ति, तस्य ज्ञानेन परं वैराग्यं भवति। तदा दृष्टविषयेषु अनुश्रविकविषयेषु स्वयमेव विरक्ति भवति। तस्य नाम परं वैराग्यं। तत् परं वैराग्यं। किं परं वैराग्यं? यदा गुणवैतृष्ण्यं भवति। कदा गुणवैतृष्ण्यं भवति? यदा पुरुषख्याति भवति, आत्मविषये ज्ञानं भवति, तदा अस्माकं चित्तवृत्तयः निरुद्धा भवन्ति। तदा किं भवति? अग्रिमे सूत्रे तस्य विवरणं कृतमस्ति। वितर्क विचारानन्दास्मितानुगमात् सम्प्रज्ञातः इति सूत्रमस्ति। केषुचित् पुस्तकेषु किञ्चित् स्वल्पं पाठान्तरं दृश्यते। तत्र अस्ति वितर्क विचारानन्दास्मितारूपानुगमात् सम्प्रज्ञातः। सम्प्रज्ञातः इति काचित् चित्तस्य विशिष्टा स्थितिः अस्ति। सम्प्रज्ञात योगः, सम्प्रज्ञात समाधि इति अस्ति। सम्प्रज्ञात समाधि अस्ति, तस्य चत्वारः स्तराः वर्णिताः सन्ति। ते चत्वारः स्तराः के सन्ति? वितर्क अनुगमत, वितर्क अनुगतः स्तरः, विचार अनुगतः, आनन्दानुगतः, अस्मिता अनुगतः। एते चत्वारः स्तराः अस्माकं सम्प्रज्ञात योगस्य वर्णिताः सन्ति, सम्प्रज्ञात समाधेः वर्णिताः सन्ति। तत्र वितर्क अनुगत यः स्तरः अस्ति, तस्मिन् स्तरे स्थूल विषयेषु अस्माकं समाधि भवति। स्थूल विषयानाम् अथवा इंद्रियगोचर विषयानाम्, इंद्रियैः ग्राह्यन्ते ये विषया, तादृशेषु विषयेषु अस्माकं समाधि स्तरः भवति।
द्वितीय अस्ति विचारस्तरः। तदा स्थूल विषयेभ्यः वयम् इतोपि सूक्ष्मं लोकं प्रविशामः। तदा इन्द्रियाणां मूल विषयेषु इन्द्रियेषु अथ च अंतःकरणे अस्माकं समाधि भवति। तद्विषये अस्माकं एकाग्रता भवति। अस्मिता स्तरः अस्ति तदा अस्माकं बुद्धिस्तरे समाधि स्थिति भवति। महत्स्तरे अन्तः प्रवेशं कर्तुं शक्नुमः। स्तरः तु केवलम् अस्तित्वबोधात् अन्य विषया लुप्ताः भवन्ति। एवं चत्वारः स्तराः वितर्क विचार आनन्दः अस्मिता एतेषु अस्माकं समाधि स्थिति व्यवस्थिता भवति। अत्र वयम् एकाग्रं कर्तुं शक्नुमः चित्तम्। अग्रिमं सूत्रं वदति इतोपि अग्रिमा स्थितिः काचित् अस्ति। एतावदेव स्थितिः अस्ति, समाधि स्थितिः अथवा योगस्य स्थितिः न, तथा इतोपि अग्रिमा स्थितिः अस्ति। सा का स्थितिः अस्ति तद्विषये अग्रिमे सूत्रे वदति। विराम प्रत्ययाभ्यास पूर्वः संस्कारशेषोऽन्यः। यदा चतुर्विध योगः अस्माकं अनुभवे आगच्छति तदा अग्रे एतेषामपि विरामः भवति। एतेषां विरामः भवति। विरामानन्तरम् अग्रिमा काचित् स्थितिः अस्ति। तदा केवलं चित्तस्य संस्कारः अवशिष्टः भवति। इदानीं चित्तस्य लयस्थितिः तु न आगता, परन्तु तस्य कश्चित् संस्कारः अवशिष्टः अस्ति। तादृशः योगः तु अन्यः एव अस्ति। इदानीं पर्यन्तं वयं यत् अनुभूतिं कृतवन्तः तत्तु चित्तमाध्यमेन कृतवन्तः। यद्यपि बुद्धिपर्यन्तं गतवन्तः, यद्यपि ततोपि अग्रे गतवन्तः, परन्तु चित्तमाध्यमेन कृतवन्तः। परन्तु अग्रिमा स्थितिः अस्ति यत् चित्तस्य संस्कारमात्रमेव अवशिष्टमस्ति। तादृशी स्थितिः अस्ति, सा तु अन्या एव अस्ति इति वदति। एवं चतुर्विध योगः उक्तः। ततो अग्रे अपि विशिष्टः योगः इति उक्तः। स तु अन्य एव अस्ति, इतोपि अन्यः अस्ति इति वदति। अनन्तरं केषाम् एषा स्थितिः भवति, केषाम् एषा योगः सिद्धः भवति, तत्र अग्रिमे सूत्रे वदति। भवप्रत्ययो विदेह प्रकृतिलयानां भवप्रत्ययः विदेह प्रकृतिलयानां। विशिष्टः योगिनः अत्र वर्णिताः। एकस्तु अस्ति विदेह योगिनाः, द्वितीयः योगिनाः। एतादृशः तेषां पूर्वाभ्यासकारणतः काचित् मनसः चित्तस्य स्थितिः अस्ति।
श्रीमद्भगवद्गीतायामपि वदति बहूनां जन्मनाम् अन्ते नाम नाम तदा काचित् एतादृशी स्थितिः आगच्छति यदा अस्माकं योगे समीचीनतया प्रवेशः भवति। एकस्यैव जन्मनः प्रयासः एषः नास्ति इति योगदर्शनकाराः अथवा अस्माकं पूर्वजाः विशिष्टाः ऋषयः ते वदन्ति। तस्यैव अत्र संकेतः अस्ति। विदेहयोगिनः सन्ति ते तु देहातीताः सन्ति। देहम् अस्माकं कार्यं करोति, वयं शरीरेण कार्यं कुर्मः, यत् दायित्वम् अस्माकम् उपरि तस्य निर्वहणं वयं कुर्मः एव, परन्तु देहम् एव सर्वम् अस्ति इति तु न। अस्माकं शरीरम् अस्माकं कृते उपकरणरूपेण तादृशया भावनया ये कार्यं कुर्वन्ति तादृशा विदेहयोगिनः। मिथिलाधिपति जनकराजः विदेह आसीत्, तादृश विदेह इति वदन्ति कर्मयोगिनः। द्वितीयविधयोगिनः वर्णिता प्रकृतिलययोगिनः। ते प्रकृति विषये तत्वज्ञान दृष्ट्या सर्वं ज्ञातवन्तः सन्ति, अनुभूतवन्तः सन्ति। तादृशः प्रकृतिलययोगिनः सर्वम् एतावत् एव अस्ति इति ते जानन्ति। यथा गीतायां वर्णनमस्ति गुणागुणेषु वर्तन्त इति मत्वा न सज्जते। तो सर्वे प्रकृतिगुणाः एव परस्परं वर्तन्ते, तादृशं येषां ज्ञानम् अनुभूतिश्च अस्ति तादृशा प्रकृतिलययोगिनः सन्ति। तेषां योगः सिद्धः भवति। तत्र कारणं तु भवप्रत्यय एव अस्ति। अस्मिन् जन्मनि ते जन्म प्राप्तवन्तः, तदेव कारणमस्ति। स्वल्पम् अभ्यासं कुर्वन्ति, यत्र अभ्यासः तैः त्यक्तः अस्ति ततः अग्रे तेषाम् अनुवर्तनं भवति, तदा तेषां योगः सिद्धः भवति। तथा विदेह प्रकृतिलयः योगिनः ये सन्ति, विदेहयोगिनः प्रकृतिलययोगिनः च, ते तु सामान्यते जन्म प्राप्तवन्तः मनुष्यरूपेण, योगे प्रवृत्ता जाता, तेषां सहजरूपेण योगे गति भवति। अन्यविधः साधकाः ये सन्ति तेषां विषये किं वदति सूत्रकारः। यथा वयं तु विदेहः अपि न स्मः, प्रकृतिलयः अपि न स्मः, अस्माकं स्थितिः तु अन्या अस्ति। तादृशानां कृते कः निर्देशः? अग्रिमे सूत्रे तद्वदति। श्रद्धा वीर्य स्मृति समाधि प्रज्ञा पूर्वक इतरेषाम् अन्येषां विदेह अथ च प्रकृतिलयेभ्यः ये अन्ये सन्ति, इतरे सन्ति, तेषां कथं योगः सिद्धः भवति? तेषाम् एषः योगः सिद्धः भवति श्रद्धापूर्वकं यदा कुर्वन्ति, वीर्यपूर्वकं यदा कुर्वन्ति, स्मृतिपूर्वकं कुर्वन्ति, समाधिपूर्वकं प्रज्ञापूर्वकं कुर्वन्ति। यदि श्रद्धया अत्र लग्ना भवन्ति तदा श्रमपूर्वकं, वीरतापूर्वकं नाम परिश्रमपूर्वकं यदा तत्र श्रमं कुर्वन्ति, श्रद्धा युक्ताः भवन्ति, तत्र श्रमं कुर्वन्ति, निरन्तररूपेण तस्मिन् कार्ये परिश्रमपूर्वकं लग्नाः सन्ति, स्मरणपूर्वकं कुर्वन्ति, यत् करणीयमस्ति तस्य स्मृतिपूर्वकं कुर्वन्ति, तदा समाधीनाम् एकाग्रतापूर्वकं कुर्वन्ति, तत्रैव एकाग्रं कुर्वन्ति आत्मानं, तेषां प्रज्ञापूर्वकं ज्ञानपूर्वकं, तस्य यदा ज्ञानपूर्वकं कुर्वन्ति यन्त्रवत् केवलं न, तदा तेषाम् एषः योगः सिद्धः भवति, सम्प्रज्ञात योगः इति उक्तम्। एकवारं पुनः सूत्रं वदामि। श्रद्धा वीर्य स्मृति समाधि प्रज्ञा पूर्वक इतरेषाम्। तत्रापि
अग्रे विशेषतया कथम शीघ्रता भवति इति अग्रिमे सूत्रे वर्ति तीव्र संवेगानामासन्नः यदा अस्माकं संवेगाः तीव्राः भवन्ति अस्माकं अंतःकरणं तत्रैव संयुक्तं भवति तदा एषः योगः समीपे भवति आसन्नः भवति शीघ्रं सिद्धः भवति यदि अस्माकं पूर्णतया भावना तत्र लग्ना अस्ति तदा एषः योगः शीघ्रं सिद्धः भवति तीव्र संवेगानाम् आसन्नः ये तीव्र संवेगाः सन्ति येषां संवेगाः तीव्राः सन्ति तेषां समीपे एव योगः एषः भवति तेषां शीघ्रम् अत्र प्राप्ति भवति अग्रे अपि अग्रिमे सूत्रे अपि किञ्चित् विशिष्टम् एतद् विषये एव उक्तमस्ति मृदु मध्याधिमात्रत्वात् ततोपि विशेषः ततो अपि विशेषः अस्ति कथं ततोपि विशेषः एतस्य मात्रा अपि अस्ति मृदु मध्य अधिमात्रम् यदि मृदु मात्रा अस्ति स्वल्पकालं कुर्मः वयं तत्र अधिकं कालं न यापयामः तर्हि मृदु मात्रा अस्ति मध्य मात्रा अस्ति यदि वयं किञ्चित् अधिकं कालं यावत् मध्यम स्तरे समीचीनम् एतत् कार्यनिमित्तं प्राथमिकता दातव्या अस्ति आद्यता दातव्या अस्ति तर्हि तत्र मध्यमात्रा अधिमात्र एकम् एव मुख्यं कार्यम् एतत् करणीयमस्ति अन्यानि सर्वाणि कार्याणि गौणकार्याणि सन्ति तेषां कृते यावत् अति आवश्यकम् अस्ति तावत् कुर्मः मम मुख्यकार्यम् एतदेव अस्ति इति अधिमात्रं तादृशानां मृदु मध्य अधिमात्र साधकानाम् इतोपि विशेषः भवति यदि अधिमात्रं भवति तर्हि शीघ्रं भवति मध्यमो भवति तर्हि किञ्चित् विलम्बेन भवति मृदु भवति तर्हि अस्तु योगमार्गे ते अपि प्रवृत्ताः सन्ति स्वल्पं कार्यं तेषाम् अपि भवति एव प्राप्नुवन्ति कथञ्चित् लग्नाः सन्ति तस्मिन् मार्गे एवम् अभ्यास वैराग्यम् एतयोः विषये उक्तमस्ति अभ्यास वैराग्येन किं भवति चित्तवृत्तीनां निरोधः भवति अनन्तरं चतुर्विध तेषां वितर्क विचार आनंद अस्मिता अनुगमात् तेषां चतुर्विधा अपि समाधि स्थिति भवति योग स्थिति भवति संप्रज्ञातः सः योगः उक्तः अस्ति यदा संस्कार शेषः एव भवति अस्माकं चित्तम् और प्रत्ययानां विरामः भवति तदा तस्य स्थितिः तु अन्या एव अस्ति स तु विशिष्टा एव योगः अस्ति भव विदेह योगिनः प्रकृतिलय योगिनः ये सन्ति तेषां तु अस्मिन् जन्मनि ते अस्मिन् जन्म प्राप्तवन्तः अनन्तरं योगमार्गे प्रवृत्ता तेषां शीघ्रमेव सिद्धिः भवति भवप्रत्यये एव तेषां कारणम् अस्ति योगस्य अन्येषां ये साधकाः नूतनाः सन्ति तेषां तु श्रद्धा वीर्य स्मृति समाधि प्रज्ञा एवं पञ्च कारकाणि उक्तानि सन्ति एतेषां यदि ते आलम्बनं कुर्वन्ति अभ्यासं कुर्वन्ति तदा तेषाम् अपि एषः योगः सिद्धः भवति तत्रापि यदि मनसः भावना तीव्राः सन्ति तर्हि शीघ्रं तेषां सिद्धिः भवति तेषां योगः शीघ्रं सिद्धः भवति अनन्तरम् अस्ति यदि तेषां प्रयत्नः अभ्यासः वैराग्यं तु मृदवः सन्ति तदा सामान्यस्थितिः भवति मध्यमात्राः सन्ति तर्हि किञ्चित् वेगेन तेषां योगः सिद्धः भवति यदि अधिमात्रमस्ति एकमात्रम् एतदेव कार्यं करणीयमस्ति मया योग तो समाधि स्थितिः प्राप्तव्या एव चित्तवृत्तीनां निरोधः भवतु एव यदि तथा प्रयत्नं कुर्वन्ति तदा तेषां तु शीघ्रम् एषः योगः सिद्धः भवति एतावत् पर्यन्तम् अभ्यासस्य वैराग्यस्य च विषयः वर्णितः अस्ति
अभ्यास वैराग्याभ्याम तन्निरोधः इति एक उपायः चित्तवृत्ति निरोधस्य उक्तः अस्ति। इदानीं द्वितीयम् उपायं वदति सूत्रकारः। द्वितीय उपाय अस्ति ईश्वर प्रणिधानाद्वा। प्रथम उपाय तो उक्तः अस्ति अभ्यास वैराग्याभ्याम तन्निरोधः। द्वितीय उपाय इदानीं चित्तवृत्ति निरोधस्य उक्तः ईश्वर प्रणिधान वा अथवा वा इति विकल्पेन। ईश्वर प्रणिधानात् ईश्वर प्रणिधान द्वारा अथवा चित्तवृत्ति निरोध ईश्वर प्रणिधानेन भवति। ईश्वर प्रणिधान यत् उक्तम् अस्ति तद् विषये अग्रिमे चक्रे वर्णयामः, पठामः। मंत्रं वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति।